श्रीमद् वाल्मीकिरामायणम् अरण्यकाण्डं पञ्चचत्वारिंशः सर्गः। रामस्वरम् अनुकुर्वतो मारीचस्य हासीते लक्ष्मणेत्येव माक्रोश श्रुत्वा वञ्चिता सीता रामविशदमाशङ्कमाना तद्रक्षणाय लक्ष्मण प्रेषयति। नाय राघवाक्रोशो राक्षसमायेय सा बिभीहीति वदन्तं लक्ष्मण सीता दुश्रव श्रावयति। तेनाविद्धौ लक्ष्मणः सीतां प्रणम्य शब्दम् अनुलक्षीकृत्य प्रतस्थे। आर्तस्वरन्तु तं भर्तुर्विज्ञाय सदृशं वने उवाच लक्ष्मणं सीता गच्छ जानीहि राघवं न हि मे जीवितं स्थाने हृदयं वावतिष्ठति। क्रोशतः परमार्थस्य श्रुतशब्दो मया भृशम् आक्रान्दमानं तु वने भ्रातरं त्रातुमर्हसि। तं क्षिप्रमभिधावत्वं भ्रातरं शरणैषिणं रक्षसां वशमापन्नं सिंहानामिव गोवृषं न जगाम रथोत्कस्तु भ्रातुराज्ञाय शासनम्। तमुवाच ततस्तत्र कुपिता जनकात्मजा सौमित्रे मित्ररूपेण भ्रातुस्त्वमसि शत्रुवत् यस्त्वम् अस्यामवस्थायां भ्रातरं नाभिपद्यसे इच्छसि त्वं विनश्यन्तं रामं लक्ष्मणमत्कृते लोभातु मत्कृते नूनं नानुगच्छसि राघवं व्यसनं ते प्रियं मन्ये स्नेहो भ्रातरि नास्ति ते तेन तिष्ठसि विश्रब्धं तमपश्यन् महाद्युतीं किं हि संशयमापन्ने तस्मिन्निह मया भवेत् कर्तव्यमिह तिष्ठन्त्या यत् प्रधानस्त्वमागतः एवं ब्रुवाणां वैदेहीं बाष्पशोकसमन्विताम् अब्रवील्लक्ष्मणस्त्रस्तां सीता मृगवद्रुमिव पन्नागसुरगन्धर्वम् देवदानव राक्षसैः अशक्यस्तव वैदेही भर्ता जेतुं न संशयः देवि देव मनुष्येषु गन्धर्वेषु पतत्रिषु राक्षसेषु पिशाचेषु किन्नरेषु मृगेषु च दानवेषु च घोरेषु न सविद्येत शोभने यो रामं प्रतियुध्येत समरे वासवोपमम् अवध्यः समरे रामो नैवं त्वं वक्तुमर्हसि न त्वामस्ति मन्वने हातुमुत्सहे राघवं विना अनिवार्यं बलं तस्य बलैर्बलवितामपि त्रिभिर्लोकैः समुद्दितैः मेश्वरैः सामरैरपि हृदयं निर्वृत्तं तेस्तु सन्तापस्त्यज्यतां तव आगमिष्यति ते भर्ता शीघ्रं हत्वा मृगोत्तमम्। न स तस्य खरो व्यक्तं न कश्चिदपि दैवतः गन्धर्वनगरप्रज्ञा माया तस्य च राक्षसः न्यासभूतासि वैदेही न्यस्ता मयि महात्मना रामेण त्वं वरारोह्ये न त्वां त्यक्तुमिहोत्सहे कृतवैराश्य कल्याणी वयमेतैर्निशाचरैः खरस्य निधने देवी जनस्थानवधं प्रति राक्षसा विविधा वाचो व्याहरन्ति महावने हिंसा विहारा वैदेही न चिन्तयितुमर्हसि लक्ष्मणेनैव मुक्ति
रक्ता तु क्रुद्धा संरक्तलोचना अब्रवेत् परुषं वाक्यं लक्ष्मणं सत्यवादिनम् अनार्यकरुणारम्य नृशंसकुलपांसन अहं तव प्रियं मन्ये रामस्य व्यसनं महत् रामस्य व्यसनं दृष्ट्वा तेनैतानि प्रभाषसे नैव चित्रं समत्नेषु पापं लक्ष्मण यद्भवेत् त्वद्विदेषु नृशंसेषु नित्यं प्रच्छन्न चारिपु सुदुष्टस्त्वं वने रामं एकमेकोऽनुगच्छसि मम हेतोः प्रतिच्छन्नः प्रयुक्तो भरतेन वा तन्न सिध्यति सौमित्रे तवापि भरतस्य वा कथमिन्दीवरश्यामं रामं पद्मनिबेक्षणम् उपसांश्रित्य भर्तारं कामयेयं पृथग्जनं समक्षं तव सौमित्रे प्राणांस्त्यक्ष्याम्य संशयं रामं विना क्षणमपि नैव जीवामि भूतले इत्युक्तः परुषं वाक्यं सीतया रोमहर्षणम् अब्रवील्लक्ष्मण सीतां प्राञ्जलिः स जितेन्द्रियः उत्तरं नोत्सहे वक्तुं दैवतं भवति मम वाक्यमप्रतिरूपं तु न चित्रं त्रिषु स्त्रीषु मैथिली स्वभावस्त्वेष नारीणामेषु लोकेषु दृश्यते विमुक्तधर्माश्च बलास्तीक्ष्णा भेदकरा स्त्रियः न सहे कीदृशं वाक्यं वैदेही जनकात्मजे श्रोत्रयोरुभयोर्मध्ये तप्तनारा च सन्निभम् उपशृण्वन्तु मे सर्वे साक्षिणो हि वनेचराः न्यायवादी यथा वाक्यम् उक्तोऽहं परुषं त्वया जिगत्वा मध्य विनश्यन्ति यन्मामेवं विशङ्कसे स्त्रीत्वा दृष्टस्वभावेन गुरुवाक्ये व्यवस्थितं गच्छामि यत्र काकुत्स्थः स्वस्ति तेऽस्तु वरानने रक्षन्तु त्वां विशालाक्षि समग्रावनदेवताः निमित्तानि हि घोराणि यानि प्रादुर्भवन्ति मे अपि त्वां सह रामेण पश्येयं पुनरागतः लक्ष्मणेनैव मुक्ता तु रुदति जनकात्मजा प्रत्युवाच ततो वाक्यं तीव्रबाष्पपरिप्लुता गोदावरीं प्रवेक्ष्यामि हीना रामेण लक्ष्मण आबन्धिष्येऽथवा त्यक्ष्ये विपमे देहमात्मनः पिबामि वा विषं तीक्ष्णं प्रवेक्ष्यामि हुताशनं न त्वहं राघवादन्यं कदापि पुरुषं स्पृशे इति लक्ष्मणमाश्रित्य सीता शोकसमन्विता पाणिभ्यां रुदति दुःखादुतरं प्रजगानः तमार्तरूपां विमनारुदन्तीं सौमित्रिरालोक्य विशालनेत्राम् आश्वासयामास न चैव भर्तुस्तं भ्रातरं किञ्चिदुवाच सीतां ततस्तु सीतामभिवाद्य लक्ष्मणः कृताञ्जलि किञ्चिदभिप्राण प्रणम्य अवेक्षमानो बहुशस्स मैथिलीं जगाम रामस्य समीपमात्मवान् इत्याशये श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे पञ्चचत्वारिंशः सर्गः।